कुल्याय नमः पार्याय च भार्याय नमः प्रकरणाय च उद्धरणाय नमः तार्याय च वाद्याय नमः चष्प्याय च भे सिगत्याय च प्रवाद्याय च नमः विण्याय च प्रवत्याय च नमः किङ्गं दिराय च क्षेणाय च नमः कवर्दने च पुरस्ते च नमः अगोश्चाय च गृह्याय च नमः स्थल्प्याय च गेख्याय च नमः काट्याय च गह्वरेश्चाय च नमः हृदयाय च नमेश्व्याय च नमः पागं सव्याय शुष्काय च रित्याय च नमः लोप्याय च लोप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च वर्णदित्याय च नमः पुरमाणाय च विघ्नते च नमः अखिलते च प्रक्षिलते च नमः वक्षिरिकेभ्यो देवानां हृदयेभ्यो नमः क्षीणकेभ्यो नमः आनिरतेभ्यो नमाभिमुखेभ्यत्राभेन्द्रस्वरे दरिद्रनिर्णोयिता येषां पुरुषाणामेषां मृजूनां वेदमोहेषाङ्गिञ्जनामते ಮೃಗಾನ